उत्तरार्धे श्वेतपुरः कल्पे वैवस्वतमन्वन्तरे कलियुगे वृतोपादे जम्बोद्भीपे भरतवर्षे भरतखण्डे दण्डकारण्यां गोदावर्याः दक्षिणे तीरे शाल्वांसिके बौद्धावतारे रामक्षेत्रे सिन्नुत्तमानि व्यवहारिके चाण्डमानीयस्यादि प्रभुवादि सृष्टिसंवत्सराणामध्ये श्रीनुतो श्री क्रोधिनाम संवत्सरस्य उत्तरायणे शुभाभ्यां प्रवेशोने मुहूर्ते मातृब्रह्मणः द्वितीयप्रार्थे श्वेतपुरः कल्पे वैवस्वतमन्वन्तरे कलियुगे वृतोपादे जम्बोद्भीपे भरतवर्षे भरतखण्डे दण्डकारण्यां गोदावर्याः दक्षिणे तीरे शालिवांसके बौद्धावतारे रामक्षेत्रे सुवर्तमाने व्यवहारिके चान्द्रमानीयस्यादि प्रभुवादि सृष्टिसंवत्सराणामध्ये श्रीनुतो श्री क्रोधिनाम संवत्सरस्य उत्तरायणे शशि ऋतुपाल्गुणमासे शुक्लपक्षस्यां वासरः वासरस्थो वासरयुक्तायां गुरुवासरयुक्तायां शुभनक्षत्र उत्तरानक्षत्रयुक्तायां शुभयोगाय शुभकर्णाय एवं गुणविशेषेण वसिष्ठायां शुभतिथौ चतुर्दश्यां पौर्णम्यां शुभतिथौ श्रीपरमेश्वरप्रीत्यर्थं प्रातःकालसमये प्रातःकालसमये लक्ष्मीनरसिंहस्वामिदेवताभ्यो नमः फलपञ्चामृतस्नानाभिषेकस्नानाञ्च करिष्ये। ओं श्री लक्ष्मी नरसिंहाय नमः। ओं पृथिव्यात्मने गन्धं समर्पयामि आकाशात्मने पुष्पं समर्पयामि वायुतत्त्वात्मने धूपमाग्रापयामि रक्ततत्त्वात्मने दीपं दर्शयामि अमृततत्त्वात्मयोक्तोपहारं निवेदयामि। सुरभिधामुकाकृत्रणः शितारिषदो दधिनास्तवजामि दधिनस्नानान्तरे शुद्धोदकस्नानं समर्पयामि याप्फलनीत्याः फलाः पुष्पा ॐ दधिक्रावृणोः कारिशं विष्णोरस्वस्य वाजिनः सुरभिधामुकाकृत्रणः योगं शितारिषदो दधिनास्तवजामि दधिनस्नानान्तरे शुद्धोदकस्नानं समर्पयामि फलस्नानान्तरे शुद्धोदकस्नानं समर्पयामि याप्फलनीत्याः फलाः पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसोदास्तानमुञ्चन्तुं रसः फलस्नानं समर्पयामि फलस्नानान्तरे शुद्धोदकस्नानं समर्पयामि। ॐ जन्तुप मधुवातारुकायते मधुक्षरन्ति सन्दवः मार्गीः नः सन्तोषसीः मधुरक्तमतोषसि मधुमत्वात्मकः मधुद्धोवस्तुनपितः मधुमान्नस्तसूर्यः मार्गेकामो भवन्तुनः मधुनास्तवयामि मधुनस्नानान्तरे शुद्धोदकस्नानं समर्पयामि। मेलकिट्को केळकोबेड मधुस्नानान्तरे शुद्धोदकस्नानं समर्पयामि याप्फलनीत्याः फलाः पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसोदास्तानमुञ्चन्तुं रसः फलोदकेन स्तवयामि। ॐ मधुमातारुतायते मधुक्षरन्ति सिन्धवः मार्गीः नः सन्तोषसीः मधुरक्तमतोषसि मधुमत्वात्मकं रजः मधुज्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमान्नस्तसूर्यः मार्गेर्गावो भवन्तु नः मधुनास्तवयामि मधुनस्नानान्तरे शुद्धोदकस्नानं समर्पयामि। यां स्वादुपवस्पतिव्याय जन्मने स्वादुरिन्द्राहाय सोवीतु नाम्नेः स्वादुर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमान्हदाहाभ्यः शर्करयास्तवयामि चक्रस्नानान्तरे शुद्धोदकस्नानं समर्पयामि। गंगे तुमनीजीवा गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु जलेस्मिन् सन्निधिं कुरु। ಏನು ಹೇಳ್ರಿ
ಅಲ್ಲಿದೆ ಆ ಕಡೆ ಕಾಯಿಲೆ. ಅಲ್ಲ ಇದು ತೂತ ಹೋಲ್ ಮಾಡೋದು ತೆಂಗಿನಕಾಯಿ. ಓಂ ನಮೋ ನಾರಾಯಣಾಯ ಓಂ ನಮೋ ಭಗವತೆ ವಾಸುದೇವಾಯ. ಅದು ಬೇಕು ನಾನು ಭದ್ರವಾಗಿ ಇಟ್ಕೊಂಡಿದ್ದೀನಿ ಅಭಿಷೇಕಕ್ಕೆ ಅಂತ. ಸಿಗಲ್ಲ. ಇಟ್ಕೊಂಡಿದ್ದೆ ನಾನು. ಗಾಳಿಯಿಂದ ಕಳಿಸಿ. ओम या फलबीजाः फलाः पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानं चन्द्रगुं रसः फलोदकेन स्तपयामि फलस्नानान्तरे शुद्धोदकस्नानं समर्पयामि गङ्गे चमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। ओम भूः पुरुषमावामि ओम भुवः पुरुषमावामि ओम सुवः पुरुषमावायामि ओम भूर्भुवस्सुवः पुरुषमावाहयामि स्थापयामि पूजयामि अभिमुखीकरोमि। ओम तच्छ्रेयोरारुणीमहे गातुं विघ्नाय गातुं विघ्नपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः चंडो हस्तद्विपदेः चतुष्पदे ओम शांति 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 ओम शांति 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 ओम नमो नारायणाय ओम नमो भगवते वासुदेवाय। ओम तच्चयोरारुणीमहे गातुं विघ्नाय गातुं विघ्नपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वङ्गगातुवेशनं शन्नो हस्तद्विपदेः चतुष्पदे ओम शांति शांति शांतिः। ओम सहस्रदेवजा पुरुषः सहस्राक्षसहस्रपादसमोऽपि विश्वतो रत्वा अत्यतेष्टद्दशां गुणं पुरुष एवेदकं सर्वं यद्भूतं यश्च पुण्यं उतामृतत्वशेषानः यदन्नेनाद्रोहते एतावानस्य अतोऽध्यायागस्य पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यावृतन्दिवे त्रिपादोपवदैः पादोऽस्येह अपवात्पुनः ततो विश्वन्वक्रामत शासनानशने हवि तस्मात् विराडजायत विराजो हरिपूरुषः स जातो हत्यरिष्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषाः देवानिर्गमतन्वत वसन्तो हस्यासीधाढ्यं भीष्महिद्मश्चरद्गमिः सप्तास्यासन् परिदयः त्रिसप्तसमितः कृताः देवायद्दिग्गं तन्वानाः अबद्धं पुरुषं पशुं त्रैयज्ञं बहिर्षिप्रोक्षण्ः पुरुषं जातमग्रतः तेन देवाः यजन्त साभ्या ऋषयश्च ये तस्माः दिग्नाः सर्वभूतः ऋचः सामानि जग्निरे चन्दागुंसि जग्निरे तस्माः ख्याताः जावयः यत्पुरुषं विदुदः कतिधा विकल्पयन् मुखं किमस्य को बाहो का भूरो बाधा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराभिन्यकृतः पूर्वोषधस्य यद्वैश्यः अध्यात्मी शूद्रो हजायत चन्द्रवामनसो जातः चक्षुर्शूद्रो रजायत
स्वस्तिकादिन्द्रश्चाग्निश्च प्राणाद्वाजोरघायत विष्णोरौ समवर्तत तद्भ्यां गोविन्दशस्त्रोत्राहातो लोकाग्निः कल्पयन् वेदाहमेतं पुरुषं महन्तं आदित्यवर्णं तपसस्कृपाये सर्वाणि रूपाणि नित्यलीलः नामानि कृत्वापि वदन् यदा स्नेः दातापुरस्ताजवदाजहार कृष्णप्रविद्वावृजधस्तरस्तः त्वमेवं विद्वानमृतः भूति नान्यं पन्था विद्यते जनाय प्रजापतिश्चरजगद्वे हिंसः अजायमानो बहुधा विधायते तत्शरीरात् परिजानन्ति योनिः परीक्षीणां पदमिच्छन्ति वेदसः यो देवेभ्यः तपते यो देवानाहं पुरोहितः पूर्वोजो देवेभ्यो जातः नमो ऋगाय ब्राह्मये ऋजं ब्राह्मं जनयन्तः देवाः प्रेतदब्रुवन् यस्वैवं राहं मनोऽभ्यात् तस्य देवाः दन्धकेः वीक्षते लक्ष्मीशपत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनोभ्यात्तम् इष्टं मुनिषाण अमुं मुनिषाण सर्वं मुनिषाण तस्यैजोरापुरीमहे यातुं यज्ञाय यातुं यज्ञपतये दैवीः स्वस्तिरस्तुनः स्वस्तिर्वानरेभ्यः ऊर्ध्वञ्जिगातवेषजं षण्णो हस्तद्विपदेः पञ्चतस्पदे ॐ शान्तिः ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरजः दिवीव चक्षुरातनं तद्विप्रासो विपन्यव याद्यवाचं तत्त्वविन्दते विष्णोऽद्यत्परमं पदम् ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरजः गिरीव चक्षुरापदं तद्वक्त्रासो विसंयव याज्ञवाचं तत्त्वविन्दते विष्णोऽद्यत्परमं पदम् ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यवामस्त्वं चन्द्रं भूर्भुवस्सुभरो गणादीहिं पूर्वमुच्चार्य वर्णादीहिं तदनन्तरम् अनुस्मारपरतरः अग्नेहेन्दुविशतं कारेण रुद्धं ये तत्सवमनस्वरूपं चकारपूर्वरूपम् अकारो मध्यमरूपं सिन्दुरस्तररूपं नारस्कन्धानं सगुंहितास्कन्धिः वैचारणीकविख्यात गणकऋषिः निषद्गायत्री छन्दः ॐ श्रीमन्महागणपतिर्देवत ॐ गणगणपतये नमः ॐ वास्तवेरुषं देवं विश्वाक्षं विश्वशम्भवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमां विश्वन्नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवने ततिं विश्वस्यात्मीश्वरकं शाश्वतकं योमश्वरं नारायणं महात्मेयं विश्वात्मानं महागणं नारायणपरो ज्योतिरात्मा नारायणपुरः नारायणपरं ब्रह्मावत्वन्नारायणपरः नारायणपरोऽध्याताध्यानं नारायणपरः यज्जगत्सर्वं दृष्टतेः शोयते विव अन्तर्भृत्य तत्सर्वं व्याप्तनारायणस्थितः अनन्तमोभ्ययं सवितं समुद्रेन्तं विश्वशम्भवं पद्मकोशप्रदेशाकं हृदयं चाप्यलोकम् अतोदिष्ठान्तस्यान्तेनाभ्यामप्रतिष्ठते ज्वालमालाकुलं भाते विश्वस्यायतनं महत् सन्ततकं शिवादस्तरं भक्त्याकोशसन्निभं तस्यान्ते सुदृगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये वण्यशिखाहणीयोः व्यवस्थितः नीलतोयतमध्यस्य दिग्दुल्लेखे भवासुरः नीवानशोकवत्तन्मे पीतावाः
तस्याः शिखायामध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स ऋषेन्द्रसूक्ष्मपरमस्फुराट ऋतकं सत्यं परब्रह्म पुरुषं कृष्णपिङ्गळम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो